कार्तवीर्यार्जुनो नमः राजबाहु सहस्रवन् तस्य स्मरण मात्रेण गतं नष्टं च लभ्यते। ओम कार्तवीर्यार्जुनो नमः राजबाहु सहस्रवन् तस्य स्मरणमात्रेण गतं नष्टं च लभ्यते। ओम कार्तवीर्यार्जुनो नमः राजबाहु सहस्रवन् तस्य स्मरणमात्रेण गतं नष्टं च लभ्यते। ओम कार्तवीर्यार्जुनो नमः राजबाहु सहस्रवन् तस्य स्मरणमात्रेण गतं नष्टं च लभ्यते। ओम कार्तवीर्यार्जुनो नमः राजबाहु सहस्रवन् तस्य स्मरणमात्रेण गतं नष्टं च लभ्यते। ओम कार्तवीर्यार्जुनो नमः राजबाहु सहस्रवन् तस्य स्मरणमात्रेण गतं नष्टं च लभ्यते। ओम कार्तवीर्यार्जुनो नमः राजबाहु सहस्रवन् तस्य स्मरणमात्रेण गतं नष्टं च लभ्यते। ओम कार्तवीर्यार्जुनो नमः राजबाहु सहस्रवन् तस्य स्मरणमात्रेण गतं नष्टं च लभ्यते। ओम कार्तवीर्यार्जुनो नमः राजबाहु सहस्रवन् तस्य स्मरणमात्रेण गतं नष्टं च लभ्यते। ओम कार्तवीर्यार्जुनो नमः राजबाहु सहस्रवन् तस्य स्मरणमात्रेण गतं नष्टं च लभ्यते। ओम कार्तवीर्यार्जुनो नमः राजबाहु सहस्रवन् तस्य स्मरणमात्रेण गतं नष्टं च लभ्यते। ओम कार्तवीर्यार्जुनो नमः राजबाहु सहस्रवन् तस्य स्मरणमात्रेण गतं नष्टं च लभ्यते। ओम कार्तवीर्यार्जुनो नमः राजबाहु सहस्रवन् तस्य स्मरणमात्रेण गतं नष्टं च लभ्यते। ओम कार्तवीर्यार्जुनो नमः राजबाहु सहस्रवन् तस्य स्मरणमात्रेण गतं नष्टं च लभ्यते। ओम कार्तवीर्यार्जुनो नमः राजबाहु सहस्रवन् तस्य स्मरणमात्रेण गतं नष्टं च लभ्यते। ओम कार्तवीर्यार्जुनो नमः राजबाहु सहस्रवन् तस्य स्मरणमात्रेण गतं नष्टं च लभ्यते। ओम कार्तवीर्यार्जुनो नमः राजबाहु सहस्रवन् तस्य स्मरणमात्रेण गतं नष्टं च लभ्यते। ओम कार्तवीर्यार्जुनो नमः राजबाहु सहस्रवन् तस्य स्मरणमात्रेण गतं नष्टं च लभ्यते। ओम कार्तवीर्यार्जुनो नमः राजबाहु सहस्रवन् तस्य स्मरणमात्रेण गतं नष्टं च लभ्यते। ओम कार्तवीर्यार्जुनो नमः राजबाहु सहस्रवन् तस्य स्मरणमात्रेण
गतं नष्टं च लभ्यते। ॐ कार्तवीर्यार्जुनो नमः राजबाहुसहस्रवन् तत्स्मरणमात्रेण गतं नष्टं च लभ्यते। ॐ कार्तवीर्यार्जुनो नमः राजबाहुसहस्रवन् तस्य स्मरणमात्रेण गतं नष्टं च लभ्यते। ॐ कार्तवीर्यार्जुनो नमः राजबाहुसहस्रवन् तस्य स्मरणमात्रेण गतं नष्टं च लभ्यते। ॐ कार्तवीर्यार्जुनो नमः राजबाहुसहस्रवन् तस्य स्मरणमात्रेण गतं नष्टं च लभ्यते। ॐ कार्तवीर्यार्जुनो नमः राजबाहुसहस्रवन् तस्य स्मरणमात्रेण गतं नष्टं च लभ्यते। ॐ कार्तवीर्यार्जुनो नमः राजबाहुसहस्रवन् तस्य स्मरणमात्रेण गतं नष्टं च लभ्यते। ॐ कार्तवीर्यार्जुनो नमः राजबाहुसहस्रवन् तस्य स्मरणमात्रेण गतं नष्टं च लभ्यते। ॐ कार्तवीर्यार्जुनो नमः राजबाहुसहस्रवन् तस्य स्मरणमात्रेण गतं नष्टं च लभ्यते। ॐ कार्तवीर्यार्जुनो नमः राजबाहुसहस्रवन् तस्य स्मरणमात्रेण गतं नष्टं च लभ्यते। ॐ कार्तवीर्यार्जुनो नमः राजबाहुसहस्रवन् तस्य स्मरणमात्रेण गतं नष्टं च लभ्यते।